यं ब्रह्मा वरुणेन्द्ररुद्रमरुतस्तुन्वन्ति दिव्ये स्तवे वेदे साङ्गपदक्रमोपनिषदे गायन्ति यं सामगा ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुसुरासुरगणा देवाय तस्मै नमः देवाय तस्मै। त्वमेव माता च पिता त्वमेव बन्धु च सखा त्वमेव विद्या द्रविणं त्वमेव सर्वं मम देव भीष्मद्रोणतटा जयद्रतजला गान्धारनीलोत्पला शल्यग्राहवती कृपेण वहनी कर्णेन वेलाकुला अश्वत्थामविकर्णघोरमकरा दुर्योधनावर्तिनी सोत्तीर्णा खलु पाण्डवैरननदी कैवर्तक केशव वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं श्रीगोपालकृष्ण श्री दत्तात्रेय श्री चक्रपाणि महाराज की जय। श्री गोविंद प्रभु सर्वज्ञ श्री चक्रधर स्वामी श्री परमात्मने नमः। अथ प्रथमोऽध्याय। धृतराष्ट्रोवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुत्सव संजय उवाच दृष्ट्वा तु पाण्डवानीकं यूढं दुर्योधनस्तदा पश्यैतां पाण्डुपुत्राणाम् आचार्य महतीं समुम् अत्र शूरा महेश्वासा भीमार्जुन समायुधि दृष्टकेतुश्च कीतान् काशीराजश्च वीर्यवान् युधा मनुष्यविक्रान्त उत्तमोजाश्च वीर्यवान् अस्माकं तु विशिष्टाये तान्निबोध द्विजोत्तम भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जय अन्ये च बहवः शूरा मदर्थे त्यक्तजीवितः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितम् अयनेषु च सर्वेषु यथा भागमवस्थितः तस्य संजनयं हर्षं कुरु वृद्ध पितामह ततः शङ्काश्च भैर्यश्च पनवानकगोमुखा ततः श्वेतैर्हयैर्युक्ते महति सन्दने स्थितौ पाञ्चजन्यं ऋषिकेशो देवदत्तं धनञ्जयः अनंत विजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषः मणिपुष्पकः
काशश्च परमेश्वासः शिखण्डी च महारथ दृष्टदुर्मो विराटस्य सात्यकिच्च पराजितो द्रुपदो द्रौपदेयश्च सर्वशः पृथिवीपते सौभद्रस्य महाबाहो शङ्कादद्मो पृथक् सघोषो धार्तराष्ट्राणां हृदयानि व्यदारयत् नभश्च पृथिवीं चैव तुमलो विनुनादयन् अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वज प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डव ऋषिकेशं तदा वाक्यमिदमाह महीपते अर्जुनवाच सेनयोरुभयोर्मध्ये रथं स्थापयामीच्युत यावदेतान् निरीक्षेऽहं योद्धुकामानवस्थितान् कर्मया सह योद्धव्यमस्मिन्नसमुद्यमे योत्समानानवेक्षेऽहं य एतेऽत्र समागतः धर्तराष्ट्रस्य दुर्बुद्धे युद्धप्रियचिकीर्षव सञ्जय उवाच एवमुक्तो ऋषिकेशो गुडाकेशेन भारत भीष्मद्रोण प्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्येतान् समवेतान् कुरुनिति तत्रापश्य स्थितान् पार्थ पितॄनथ पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा शिशूरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्षे स कौन्तेय सर्वान् बन्धूनवस्थितान् कृपया परयाविष्टो विषीदन्निदमब्रवीत् अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण युत्सुं समुपस्थितम् सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपतुश्च शरीरे मे रोमहर्षश्च जायते पाण्डियं संस्कृते हस्तात् त्वक्चैव परिदह्यते न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयो न पश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितं नो राज्यं भोगसुखानि च तयिमेवे स्थिता युद्धे प्राणां त्यक्त्वा धनानि च आचार्यः पितरः पुत्रास्तथैव च पितामहः मातुला श्वशुरा पौत्रा शाला सम्बन्धिनस्तथा एतान् न हन्तुमिच्छामि घ्नतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतो किं नो महि कृते निहत्य धर्तराष्ट्राणां का प्रीतिश्च जनार्दन पापमेवाश्रयेदस्मान् हत्वैतानाततायिनः तस्मान्नार्हा वयं हन्तुं धर्तराष्ट्रान् स्वबन्धवान् स्वजनं हि कथं हत्वा सुखिनः स्याम माधव यद्यपि ते न पश्यन्ति लोभोपहतचेतसा कुलक्षय कृतं दोषं मित्रद्रोहे च पातकम् कथं न नेयमस्माभिः पापादस्मान् निवर्तितुम् कुलक्षय कृतं दोषं प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्मा सनातन धर्मे नष्टे कुलं कृष्ण अधर्मोऽभिभवत्युत अधर्माभिभवत् कृष्ण प्रदूषन्ति कुलस्त्रियः स्त्रीषु दृष्टाशु वाष्णेय जायते वर्णशङ्कर शङ्करो नरकायैव कुलघ्नानां कुलश्च च पतन्ति पितरो हेषां लुप्तपिण्डोदकक्रियः दोषे रेते कुलघ्नानां वर्णसङ्करकारकै उत्सादन्ते जातिधर्मः कुलधर्माश्च शाश्वतः उत्सन्न कुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासो भवतीत्यनुशुश्रुम अहोबत महत्पापं कर्तुव्यवस्थिता वयम् यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यतः यदि माम प्रतीकारमशस्त्रं शस्त्रपाणय
धृतराष्ट्रारणे हन्योस्तन्मे क्षेमतरं भवेत्। सञ्जयवाच एवमुक्तार्जुनो सङ्कीर्तोपस्थोपविशत्। विसृज्य सशरं चापं शोकसंविघ्नमानस। इति श्रीमद्भगवद्गीताम् उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे अर्जुन विषाद योगो नाम प्रथमोऽध्याय। श्री गोपाल कृष्ण महाराज की जय। श्री परमात्मने नमः। अथ द्वितीयोऽध्याय। संजय उवाच तं तथा कृपयाविष्टमश्रुपूर्णाकुलेक्षणम् विषीदन्तमिदं वाक्यमुवाच मधुसूदनः। श्रीभगवानुवाच कुतस्त्वाकस्मलमिदं विषमे समुपस्थितम् अनार्यजुष्टमास्वर्ग्यमकीर्तिकरमर्जुन। क्लेब्यमास्मगमः पार्थ नैतत्त्वयुपपद्यते। क्षुद्रं हृदय दौर्बल्यं त्यक्तोत्तिष्ठ परं तप। अर्जुन उवाच कथं भीष्ममहं सङ्ख्ये द्रोणं च मधुसूदन। शिशुभिः प्रतियोत्सामि पूजार्हा वरिसूदन। गुरून् हत्वा महानुभावान् श्रेयो भोक्तुं भैक्षमपीह लोके। अत्वर्थकामस्तु गुरूनिहैव भुञ्जीव भोगान् रुधिरप्रदीप्तान्। न चेतदिद्म कतरन्नो गरीयो यद्वा जयेम यदि वा नो जयेयुः। यानेव हत्वा न जिजीविषामस्तेव स्थिता प्रमुखे धृतराष्ट्रा। कार्पण्यदोषोपहतस्वभाव पृच्छामि त्वां धर्मसम्मूढचेतः। यशेयशान्ये स्थितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधिमां तं प्रपन्नम्। न हि प्रपश्यामि ममापनुद्यात् यच्चोकमुच्छोक्षणमिन्द्रियाणाम्। आवाप्य भूमा वसपत्नमृतं राज्यं सुराणामपि चाधिपत्यम्। संजय उवाच एवमुक्त्वा ऋषिकेशं गुडाकेश परन्तप। न यस्य इति गोविन्द मुक्ता तूष्णीव भुवः। तमुवाच ऋषिकेश प्रसन्नीव भारत। सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः। श्रीभगवानुवाच अशोचानन्वशोचस्त्वं प्रज्ञावादं च भाससे। गतासूनगतासूश्च नानो शोचन्ति पंडिताः। न त्वेवाहं जातु नासं न त्वं नेमे जनाधिपः। न चैवाणा भविष्यामः सर्वे वयमतः परम्। देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा। तथा देहान्तरप्राप्ति धीरस्तत्र न मुह्यते। मात्रा स्पर्शास्तु कौन्तेय शीतोष्ण सुखदुःखदा। आगमापायिनो नित्या तातितिक्षस्व भारत। यं हि न व्यतयन्ते ते पुरुषं पुरुषर्षभ। सुख समा दुःख सुखं धीरा सम्भूतत्वाय कल्पते। नासतो विद्यते भावो नाभावो विद्यते सतः। उभयोरपि दृष्टं तस्तनयोस्तत्त्वदर्शिभिः। अविनाशी तु तद्विद्धि येन सर्वमिदं ततम्। विनाशमवेशस्य न कश्चित् कर्तुमर्हति। अन्तवन्त इमे देहा नित्यशोक्ता शरीरिणः। अनाशिनो प्रमेयस्य तस्माद्युध्यस्व भारत। य एनं व्यक्ति हन्तारं यश्चैनं मन्यते हतम्। उभौतो न विजानीतो नायमस्ति न हन्यते। न जायते म्रियते वा कदाचिन्नायं भूत्वा भविता वा न भूय। अजो नित्यं शाश्वतोऽयं पुराणो न हन्यते हन्यमाणे शरीरे। वेदा विनाशिनं नित्यं येनमजमव्ययम्। कथं स पुरुषः पार्थ कं घातयति हन्तिकम्। वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि। तथा शरीराणि विहाय जीर्णान्यानि संयाति नवानि देहि। नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः। न चैनं क्लेदयन्त्यापो
शोष्य इति मारुतः अच्छद्योऽयमदाह्योऽयमक्लिद्यो शोष्य एव च नित्यः सर्वगतस्थाणो रजलोऽयं सनातनः अव्यक्तोऽयमचिन्त्योऽयमविकार्योऽयमुच्यते तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतम् तथापि त्वं महाबाहो नैवं शोचितुमर्हसि जातस्य हि ध्रुवमृत्युर्ध्रुवं जन्म मृतस्य च तस्मादपरिहार्यर्थे न त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तानि धनान्येव तत्र का परिदेवना आश्चर्यवत् पश्यति कश्चिदेनमाश्चर्यवद्वदति तथैव चान्य आश्चर्यवच्चैनमन्यः शृणोति श्रुत्वाप्येनं वेद न चैव कश्चित् देहि नित्यमवध्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न तं शोचितुमर्हसि स्वधर्ममपि चावेक्ष न विकम्पितुमर्हसि धर्मातीतोऽन्यः क्षत्रियस्य न विद्यते यदृच्छया चोपपन्नं स्वर्गद्वारमपावृतम् सुखिनः क्षत्रिया पार्थ लभन्ते तमिदृशम् अथ चेत्त्वमिमं धर्म्यं संग्रामं न करिष्यसि तथा स्वधर्मकीर्ति च हित्वा पापमवाप्स्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति दिव्ययाम् सम्भावितस्य च कीर्ति मरणादतिरिच्यते भयाद्रणादुपरतं मंसं त्यक्त्वा महारथः येषां च त्वं बहुमतो भूत्वा यास्यशिलादो आवाच्य वादं च बहून् वदिष्यन्ति तवाहितः निन्दन्तस्तव सामर्थ्ये ततो दुःखतरं नु किम् हतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महिम् तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चय सुखदुःखे समे कृत्वा लाभालाभो जयाजयो ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि एषा ते विहिता साङ्ख्ये बुद्धिर्योगे त्विमां शृणु बुद्ध्या युक्तो या पार्थ कर्मबन्धनं प्रहास्यसि नेहाविक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमपश्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धिरेकेह कुरु नन्दन बहुशाखानन्तस्य बुद्धयो व्यवसायिनः यामिमां पुष्पितं वाचं प्रवदन्त्य विपश्चितः वेदवादर्ता पार्थ नान्यदस्तीति वादिनः कामात्मानः स्वर्गपरा जन्म कर्म फलप्रदा क्रिया विशेष बहुला भोगेश्च गतिं प्रति भोगैश्वर्यप्रसक्तानां तया पौहृतचेतसाम् व्यवसायात्मिका बुद्धि समादो न विधीयते त्रैगुण्यविषया वेदा निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेम आत्मवान् यावानर्थ उदपाने सर्वतः सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानत कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भो मा ते सङ्गोऽस्तकर्मणि योगस्थ कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्धो समो भूत्वा समत्वं योग उच्यते दूरेण ह्यवरं कर्म बुद्धियोगात् धनञ्जय बुद्धो शरणमन्विष्य कृपणा फलहेतवः बुद्धियुक्तो जहातीह उभे सुकृतदुष्कृते तस्मात् योगाय युज्यस्व योगकर्मसु कौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्ता
पदं गच्छन्त्यनामयम् यदा ते मोहकलिलं बुद्धिर्वेति तरिष्यति तदा गन्तासि निर्वेदं श्रोतव्यश्च श्रुतश्च च श्रुतिविप्रतिपन्ना ते यदा स्थास्यति निश्चला समाधावचना बुद्धिस्तदा योगमाप्स्यसि अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्तस्य केशव स्थितते किं प्रवासेत किमासीत व्रजेत किम् श्रीभगवानुवाच प्रजहाति यदा कामान् सर्वान् पार्थ मनोगतान् आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्तदोच्यते दुःखेष्वनुद्विग्नमना सुखेषु विगतस्पृह वीतरागभयक्रोधः स्थितधीर्मुनिरुच्यते यः सर्वत्रानभिस्नेहस्तत्तत्प्राप्य शुभाशुभम् नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संहरते चायं कुर्मोऽङ्गानीव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः रसावर्जरसोपेश्य परं दृष्ट्वा निवर्तते यततो ह्यपि कौन्तेय पुरुषश्च विपश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसवं मनः तानि सर्वाणि संयम्य युक्त आसीत मत्परः वशीनि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसः सङ्गस्तेषुपजायते सङ्गः सञ्जायते कामः कामात् क्रोधोऽभिजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रम स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यते रागद्वेषवियुक्तैस्तु विषयानिन्द्रियश्चरन् आत्मा वशी विधेयात्मा प्रसादमधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो ह्याशु बुद्धिपर्यवतिष्ठते नास्ति बुद्धिर्युक्तस्य न चायुक्तस्य भावना न च भावयत शान्तिरशान्तस्य कृतः सुखम् इन्द्रियाणां हि चरतां यन्मनो नो विधीयते तदस्य हरति प्रज्ञा वायुर्नावमिवाम्भसि तस्मादस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता या निशा सर्वभूतानां तस्यां जागर्ति संयमी येषां जागृति भूतानि सा निशा पश्यतो मुनिः आपूर्यमानमचलप्रतिष्ठं समुद्रमाप प्रविशन्ति यद्वत् तद्वत् कामायं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी विहाय कामान्यः सर्वान् पुमांसरति निःस्पृहः निर्ममो निरहङ्कारः स शान्तिमधिगच्छति एषा ब्राह्मी स्थितिः पार्थ नैनां प्राप्य विमुह्यति स्थित्वा शामन्तकालेऽपि ब्रह्मनिर्वाणमुच्यते इति श्रीमद्भगवद्गीतासु सुपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे साङ्ख्ययोगो नाम द्वितीयोऽध्यायः श्रीगोपाल कृष्ण महाराज की जय। श्री परमात्मने नमः। अथ तृतीयोऽध्याय। अर्जुन उवाच जायसि चेत् कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्माणि घोरे मां नियोजयसि केशव व्यामीषणेव वाक्येन बुद्धिं मोहयसीव मे तदेकमदनिश्चित्य येन श्रेयोऽहमाप्नुयाम् श्रीभगवानुवाच लोकेऽस्मिन् द्विधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां न कर्मणामनारम्भा नैष्कर्म्यं पुरुषोऽश्नुते न च सन्न्यासनादेवं सिद्धिसमधिगच्छति न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृत् कार्यते ह्यवश्य कर्म सर्वप्रकृतिजैर्गुणे कर्मेन्द्रियाणि संयम्य
य आस्ते मनसा स्मरन् इन्द्रियार्थविमूढात्मा मिथ्याचार स उच्यते यस्त्विन्द्रियाणि मनसा नियम्यारभतेऽर्जुन कर्मेन्द्रिय कर्मयोगमासक्तः स विशिष्यते नियतं कुरु कर्म त्वं कर्मजायो ह्यकर्मणः शरीरे यात्रापि च ते न प्रसिद्धेद कर्मणो यत्नार्थात् कर्मणो नेत्र लोकोऽयं कर्मबन्धनः तदा तं कर्म कौन्तेय मुक्तसङ्ग समाचर स यज्ञा प्रजा सृष्ट्वा पुरोवाच प्रजापति अनेन प्रसविष्यत्वमेष्योत्तिष्ठ कामधु देवान् भावयतानेन ते देवा भावयन्तु परस्परं भावयन्तः श्रेय परमवाप्स्यत इष्टान् भोगान् यो देवा दास्यन्ते यज्ञभावितः तैर्दत्तान् प्रदायभ्यो यो भुक्तिस्तेनैव स यज्ञशिष्टाशिनः सन्तो मुञ्चन्ते सर्वकिल्बिषे भुञ्जन्ति ते तुगं पापा ये पचन्त्यात्मकारणात् अन्नात् भवन्ति भूतानि परजन्यादन्यसम्भव यज्ञात् भवति पर्जन्यो यज्ञकर्म समुद्भव कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवम् तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुवर्तयति हय अगायुरिन्द्रियारामो मोघं पार्थ स जीवति यस्त्वात्मरतिरेव स्यादात्मतृप्तस्य मानव आत्मन्येव च सन्तुष्टः तस्य कार्यं विद्यते नैव तस्य कृतेनार्थो नाकृतेनेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः तस्मादसक्त सततं कार्यं कर्म समाचर असक्तो याचरन् कर्म परमाप्नोति पुरुषः कर्मण्यैव हि संशुद्धिमास्तिता जनकादयः लोकसङ्ग्रामेवापि सम्पश्यन् कर्तुमर्हसि यद्यदाचरति श्रेष्ठस्तत्तदेवेतरो जनः स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते न मे पार्थास्ति कर्तव्यं श्रीषु लोकेषु किञ्चन नानवाप्तमवातव्यं वर्तैव च कर्मणि यदि हेऽहं न वर्तेयं जातु कर्मण्यतन्द्रितः मम वर्तमानो वर्तन्ते मनुष्या पार्थ सर्वशः उस्सिदेयुर्मे लोका न कुर्यां कर्म चेदहम् संकर्ष्य च कर्तश्यामुपण्यमिमां प्रजा सक्ताः कर्मण्य विद्वांसो यथा कुर्वन्ति भारत कुर्यान्विद्वांस्तासक्तः चिकीर्षु लोकसङ्ग्रहः न बुद्धिभेदं जनयेदज्ञानं कर्मसङ्गिना योषयेत् सर्वकर्माणि विद्यानुक्तः समाचरन् प्रकृते क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कार विमूढात्मा कर्ताहमिति मन्यते तत्त्ववित्तो महाबाहो गुणकर्म विभागयो गुणागुणेषु वर्तन्ते इति मत्वा न सज्जते प्रकृतेर्गुणसम्मूढाः सज्जन्ते गुणकर्मसु तान् कृष्णविदो मन्दान् कृष्णविन्ना विचारये मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा निराशीर्मो भूत्वा युद्धस्य विगतज्वर इमे मतमिदं नित्यमनुतिष्ठन्ति मानवः श्रद्धावन्तो न सूयन्तो मुच्यन्ते तेऽपि कर्मभिः यद्वेदभेसूयन्तो नानुतिष्ठन्ति मे मतम् सर्वज्ञानविमूढास्तान् विद्धि नष्टान् चेतसः सदृशं चेष्टते स्वस्या प्रकृते ज्ञानवानपि प्रकृतियन्ति भूतानि निग्रह किं करिष्यसि इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषो व्यवस्थितौ तयोर्नो वशमागच्छेत् तयोर्नश्य परिपन्थिनो श्रेयान् स्वधर्मविगुणा परधर्मास्वनुष्ठिता स्वधर्मानिधनं श्रेय परधर्माभयावः अर्जुन उवाच अथ केन प्रयुक्तोऽयं पापं चरति पुरुष अनिश्चानपि वार्ष्णेय बलादिव नियोजितः श्रीभगवानुवाच काम एष क्रोध एष रजोगुणसमुद्भवः महाशनो महापाप्मा
वित्तेन मिहवैरिणम् धूमेनाव्रियते वह्निर्यथादर्शो मलेन च यथोल्बेनावृतो गर्भास्तथा तेनेदमावृतम् आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामारूपेण कौन्तेय दुष्पूरेण नलेन च इन्द्रियाणि मनोबुद्धिरस्याधिष्ठानमुच्यते एते विमोहयते च ज्ञानमावृत्य देहिनम् तस्मात् त्वमिन्द्रियाण्यादौ नियम्य भरतर्षभ पाप्मानं प्रजह्यनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि पराण्याहुरिन्द्रियेभ्यः परं मनः मनसस्तु परं बुद्धिः यो बुद्धि परतस्तु स एवं बुद्धे परं बुद्ध्वा संस्तभ्यात्मानमात्मना जहि शत्रुं महाबाहो कामरूपं दुरासदम् इति श्रीमद्भगवद्गीतासु सुपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मयोगो नाम तृतीयोऽध्यायः। श्री गोपाल कृष्ण महाराज की जय। अथ चतुर्थोऽध्याय श्रीभगवानुवाच इमं विवस्वते योगं प्रोक्तवानहमव्ययम् विवस्वान् मन्वे प्राह मनोरिक्ष्वा कवे ब्रवीत् एवं परम्परा प्राप्तमिमं राजर्षयो विदुः सकाले निहमहता योगो नष्ट परं तप स एवायं मया त्यज्य योगः प्रोक्तः पुरातन भक्तोऽसि मे सखा चेति रहस्यं हेतुरुत्तमम्। अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतद्विजानीयां त्वमादौ प्रोक्तवानिति। श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेत्त परं तप अजोऽपि सन्न्यवेयात्मा भूतानामीश्वरोऽपि सन् प्रकृति स्वामधिष्ठाय सम्भवाम्यात्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृताम् धर्मसंस्थापनार्थाय सम्भवामि युगे युगे जन्म कर्म च मे दिव्यमेवं यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नेति मामेति सोऽर्जुन वीतराग भयक्रोधा मन्मया मामुपाश्रितः बहवो ज्ञानतपसा पूता मद्भावमागता ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम् मम वर्तमान वर्तन्ते मनुष्या पार्थ सर्वशः काङ्क्षन्त कर्मणां सिद्धिं यजन्त इह देवता क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः तस्य कर्तारमपि मां विद्य कर्तारमव्ययम् न मां कर्माणि लिम्पन्ति न मे कर्म फले स्पृहा इति मां योऽभिजानाति कर्मभिर्न स बध्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वे पूर्वतरं कृतं किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिता तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्ष्यसे शुभात् कर्मणो ह्यपि बोद्धव्यं च विकर्मणः अकर्मणश्च बोद्धव्यं गहना कर्मणो गति कर्मण्यकर्मय पश्येद कर्मणि च कर्मय स बुद्धिमान् मनुष्येषु स युक्तः कृष्णकर्मकृत् यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः ज्ञानाग्निदग्धकर्माणं तमाहु पंडितं बुधा त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयः कर्मण्याभिप्रवृत्तोऽपि नैव किञ्चित् करोति स निराशीर्यत चित्तात्मा त्यक्त सर्वपरिग्रह शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम्
यदृच्छालाभसन्तुष्टो द्वन्द्वातीतो विमत्सरः समसिद्धौ सिद्धौ च कृत्वापि न निबध्यते गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञायाचरत्कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्महविर्ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्म कर्म समाधिना दैवमेवापरे यज्ञं योगिन पर्युपासते ब्रह्माग्नावपरे यज्ञं यज्ञेनैवोपजुह्यते श्रोत्रादीनिन्द्रियाण्यन्ये संयमाग्निषु जुह्वति शब्दादीन् विषयानन्ये इन्द्रियाग्निषु जुह्यते सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगाग्नो जुह्यति ज्ञानदीपते द्रव्ययज्ञास्तपोयज्ञा योगयज्ञास्तथा परे स्वाध्यायज्ञानयज्ञश्च यतय संशितव्रता अपाने जुह्वति प्राणं प्राणे पानं तथा परे प्राणापानगतिरुद्ध्वा प्राणायामपरायणा अपरे नियताहारा प्राणान् प्राणेषु जुह्वति सर्वेऽप्यते यज्ञविदो यज्ञक्षपितकल्मषा यज्ञशिष्टामृतभुजो यान्ति ब्रह्म सनातनम् नायं लोकोऽस्तु यज्ञस्य कुतोऽन्यो पुरुषोत्तमम् एवं बहुविधा यज्ञा वितता ब्रह्मणो मुखे कर्मजान् तान् सर्वान् एवं ज्ञात्वा विमोक्ष्यसे श्रेयान् द्रव्यमयाद्यज्ञात् ज्ञानयज्ञ परन्तप सर्वकर्मखिलं पार्थ ज्ञाने परिसमाप्यते तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदिश्यन्ति ते ज्ञानं ज्ञानिनः तत्त्वदर्शिनः यज्ञात्वा न पुनर्मोहमेवं यास्यसि पाण्डव येन भूतानि शेषेण द्रक्ष्यसात् मन्यते मयि अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तम सर्वज्ञानप्रवीणैव रुञ्जीनं सन्तरिष्यसि यतेद्धंसि समिद्धोऽग्निर्भस्मसात् कुरुतेऽर्जुन ज्ञानाग्नि सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रमिह विद्यते तत्स्वयं योगसंसिद्ध कालेनात्मनि विन्दते श्रद्धावान् लभते ज्ञानं तत्परः संयतेन्द्रियः ज्ञानं लब्धा परं शान्तिमचिरेणाधिगच्छति अज्ञश्च श्रद्धानश्च संशयात्मा विनश्यति नायं लोकोऽस्ति न परो न सुखं न संशयात्मनम् योगसन्न्यस्तकर्माणं ज्ञानसंच्छिन्न संशयम् आत्मान्तं न कर्माणि निबध्यन्ते धनञ्जय तस्मात् ज्ञानसम्भूतं हृस्तं ज्ञानासीनात्मनः चित्वैनं संशयं योगमतिष्ठोत्तिष्ठ भारत इति श्रीमद्भगवद्गीतासु सुपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानकर्मसन्न्यासयोगो नाम चतुर्थोऽध्याय। श्री गोपाल कृष्ण महाराज की जय। अथ पंचमोऽध्याय अर्जुन उवाच सन्न्यासं कर्मणां कृष्ण पुनर्योगं च संससि इष्टेयोरेकं तन्मे ब्रूहि सुनिश्चितम्। श्रीभगवानुवाच सन्न्यासकर्मयोगस्य निःश्रेयसकरा उभौ तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते। स नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते। साङ्ख्ययोगो पृथग्बाला प्रवदन्ति न पण्डितः एकमप्यास्तं साम्यक् उभयोर्विन्दते फलम्। यत् साङ्ख्ये प्राप्यते स्थानं तद्योगैरपि गम्यते। एकं साङ्ख्यं च योगं च यः पश्यति स पश्यति। सन्न्यासस्तु महाबाहो दुःखमाप्तुमयो गतः योगयुक्तो मुनिर्ब्रह्माणचिरेणाधिगच्छति। योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मभूतात्मा कुर्वन्नपि न लिप्यते। नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित्। पश्य शृण्वस्पश्येद्योतयेत्
पुरुषं जिघ्नां नश्नन् गच्छन् सुपञ्चशन् प्रलपन् विसृजन् गृह्णन् उन्मिषन् नमिषन्नपि इन्द्रियाणि इन्द्रियार्थेषु वर्तन्त इति धारयन् ब्रह्मण्याधाय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यन्ते न स पापेन पद्मपत्रमिवाम्भसा कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिन कुर्वन्ति सङ्गं त्यक्त्वात्मशुद्धये युक्तकर्म फलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम् अयुक्तकामकारेण फले सक्तो निबध्यते सर्वकर्माणि मनसा सन्न्यस्यास्ते सुखं वशी नवद्वारे पुरे देहि नैव कुर्वन्न कार्यम् न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभु न कर्म फलसंयोग स्वभावस्तु प्रवर्तते न दत्ते कस्यचित् पापं न चैव सुकृतं विभु अज्ञानेनावृतज्ञानं तेन मुह्यन्ति जन्तवः ज्ञानेन तु तदज्ञानं येषां नाशीतमात्मनः तेषामादितवज्ञानं प्रकाश इति तत्परम् तद्बुद्धय सदात्मानस्तन्निष्ठास्तत्परायणा गच्छन्त्य पुनरावृत्ति ज्ञानानि दूतकल्मषाः विद्या विनय संपन्ने ब्राह्मणे गविहस्तिनि शुनि चैव शुपाके च पण्डित समदर्शिन इहैव तैर्जित सर्गो येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थितम् न प्रवृषेत् प्रियं प्राप्य नोद्विजेत् प्राप्य चाप्रियं स्थिरबुद्धिसम्मूढो ब्रह्मविद् ब्रह्मणे स्थितः बाह्यस्पर्शे स्वतप्तात्मा विन्दत्यात्मनि यत् सुखम् स ब्रह्मयुगयुक्तात्मा सुखमक्षयमश्नुते ये हि संस्पर्शजा भोगा दुःखयो न एव ते आद्यन्तवन्त कौन्तेय न तेषु रमते बुधः शक्नोति हैवय सोढुं प्राक्शरीरविमोक्षणा कामक्रोधोद्भवं वेगः स युक्तः स सुखे नरः योऽन्तः सुखोऽन्तरारामस्ततान्तर्ज्योतिरेव यः स योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्मनिर्वाणं ऋषयः क्षीणकल्मषः छिन्नाद्वैतायितात्मानं सर्वभूतहिते रताः कामक्रोधवियुक्तानां यतीनां यतचेतसा अभीतो ब्रह्मनिर्वाणं वर्तन्ते विदितात्मनः स्पर्शान् कृत्वा बहिर्बाह्यांश्चक्षुश्चैवान्तरे भ्रो प्राणापानो समभूत्वा कृत्वा नासाभ्यन्तरचारिणो यतेन्द्रियमनोबुद्धिर्मुनिर्मोक्षपरायण विगतेच्छा भयो क्रोधो यः सदा मुक्त एव स भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरम् सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमुच्यते इति श्रीमद्भगवद्गीतासु सुपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मसन्न्यासयोगो नाम पंचमोऽध्यायः। श्री गोपाल कृष्ण महाराज की जय। श्री परमात्मने नमः। अथ षष्ठोऽध्यायः। श्री भगवानुवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निर्नग्नी न चाक्रिय यं सन्न्यासमिति प्राहुर्योगं तं विद्धि पाण्डव न ह्यसन संकल्पो योगी भवति कश्चन अरुरुक्षोर्मुनेर्योगं कर्मकारणमुच्यते योगारूढस्य तस्यैव शमकारणमुच्यते यदा हीनेन्द्रियार्थेषु न कर्म स्वनुसज्जते सर्वसंकल्पसन्न्यासी योगारूढस्तदुच्यते उद्धरेदात्मनात्मानं नात्मानमवसादयेत् आत्मैव आत्मनो बन्धुरात्मैव रिपुरात्मनः बन्धुरात्मात्मनः तस्य येनात्मैवात्मना जितः अनात्मना तु शत्रुत्वे वर्तेत
तस्य परमात्मा समाहितः शीतोष्ण सुख दुःखेषु तथा मानापमानयोः ज्ञान तृप्तात्मा कूटस्थो वितेन्द्रियः युक्त इत्युच्यते योगी समालोष्टात्मकाञ्चन सुहृन्मित्रारिदासीन मध्यस्थ द्वेष्यबन्धुषु साधुष्यपि च पापेषु समबुद्धिर्विशिष्यते योगी युञ्जीत सततमात्मानं रहसि स्थितः एकाकी चित्तात्मा निराशीय परिग्रहः शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः नात्युच्यते नाति नीचं चेदाजीना कुशोत्तरम् तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः उपविश्य सनियुज्य योगमात्मा विशुद्धये समं काय शिरोग्रीवं धारयन्नचलं स्थिरः सम्प्रेक्ष्य नासिकाग्रं दिशश्चानवलोकयन् प्रशान्तात्मा विगतभिर्ब्रह्मचारी व्रते स्थितः मनः संयम्यमच्चित्तो योगयुक्तो आसीत् मत्परः युञ्जन्नेवं सदात्मानं योगी नियतमानसः शान्ति निर्वाण परमां संस्थामधिगच्छति नात्यश्नतस्तु योगोऽस्ति न चैकान्तमनश्नतः न चाति सर्पशीलस्य जाग्रतो नैव चार्जुन युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः यदा विनियतं चित्तमात्मन्येवावतिष्ठते निष्पृहः सर्वकामेभ्यो युक्तः युज्यते तथा यथा दीपो निवातस्थो नेङ्गते सोपमा स्मृता योगिनोऽयतचित्तस्य युज्यतो योगमात्मनो यत्र परमते चित्तं निरुद्धं योगसेवया यत्र चैवात्मनात्मानं पश्यन्नात्मनि तुष्यति सुखमात्यत्तिकं यत्यद्बुद्धिग्राह्यमतीन्द्रियम् विद्धि यत्र न चैवायं स्थितं चरति तद्वत् यं लब्ध्वा च परं लाभं मन्यते नाधिकं तत् यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते तं विद्या दुःखसंयोगवियोगं योगसौज्ञितम् स निश्चयेन योक्तव्यो योगो निर्वाणचेतसा सङ्कल्पप्रभवन् कामान् त्यक्त्वा सर्वान् शेषतः मनसेवेन्द्रियग्रामं विनियम्य समन्ततः शनै शनैरुपरम्येत् बुद्ध्या धृति गृहीतया आत्मसंस्थं मनः कृत्वा न किञ्चिदपि चिन्तयेत् यतो यतो निश्चरति मनश्चञ्चलमस्थिरम् ततस्ततो नियम्येतदात्मन्येव वशं नयेत् प्रशान्तमनसं हीनं योगिनं सुखमुत्तमम् उपैति शान्तिरजसं ब्रह्मभूतमकल्मषम् युञ्जन्नेवं सदात्मानं योगी विगतकल्मष सुखेन ब्रह्मसंस्पर्शमत्यन्तं सुखमश्नुते सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि निश्चिते योगयुक्तात्मा सर्वतः समदर्शनम् यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्यां न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितं यो मां भजते कत्वमास्थितः सर्वदा वर्तमानोऽपि स योगी मयि वर्तते आत्मोपमेन सर्वत्र समं पश्यति अर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः अर्जुन उवाच योऽयं योगस्त्वया प्रोक्त साम्येन मधुसूदन एतस्यां न पश्यामि चञ्चलत्वा स्थितिस्थिरम् चञ्चलं हि मनः कृष्ण प्रमाथि बलवदृढम् तस्यां निग्रहं मन्ये वायुरेव सुदुष्करम् श्रीभगवानुवाच संशयं महाबाहो मनो दुर्निग्रहं चलम् पश्चात्मना त्वयितथा शक्यो वक्तुमुपायतः श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते असंयतात्मना योगो दुष्प्राप्य इति मे मतिः पश्चात्मना त्वयितथा
शक्यवाप्तुमुपायिता अर्जुनोवाच अयति श्रद्धयोपेतो योगाश्चलितमानस अप्राप्य योगसंसिद्धि कां गतिं कृष्ण गच्छति कच्छिन्नो भयविभ्रष्ट छिन्नाभ्रमिव नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्राह्मणोपति तन्मे संशयं योगच्छेत्तुर्महर्षशेषतः तदन्यसंशिष्टस्य चेतनोपपद्यते श्रीभगवानुवाच पार्थ नैवेहनामुत्र विनाश तस्य विद्यते नहि कल्याणकृत्कस्य दुर्गति तात गच्छति प्राप्य पुण्यकृतां लोकानुषित्वा शाश्वती समः शुचीनां श्रीमताङ्गीः योगभ्रष्टो विजायते अथवा योगिनामेव कुले भवति धीमताम् एतद्वि दुर्लभतरं लोके जन्म इति दृशम् तत्र तं बुद्धिसंयोगं लभते पूर्वदेहिकम् एतत्ते युक्तो भूयाः संसिद्धो कुरु नन्दन पूर्वाभ्यासेन तेनैव ह्रियते यवशोऽपि सः जिज्ञासुरपि योगस्य शब्दब्रह्माति वर्तते प्रयत्नाद्यतमानस्तु योगी संशुद्ध किल्बिषः अनेकजन्म संसिद्धस्ततो याति परां गतिम् तपस्वी बोधिको योगी ज्ञानिभ्योऽपि मतोऽधिकः कर्मेभ्यश्चाधिको योगी तस्मात् योगी भवार्जुनो योगीनामपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धावान् भजति यो मां समे युक्तो तमो मतम् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे आत्मसंयमयोगो नाम षष्ठोऽध्याय। श्रीगोपालकृष्ण राज की जय। श्री परमात्मने नमः। अथ सप्तमोऽध्याय। श्री भगवानुवाच मय्यासक्तमना पार्थ योगयुञ्जन्मदाश्रय असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु। ज्ञानं तेऽहं समिज्ञानम् इदं वक्ष्यामि शेषतः। यज्ञात्वा नेयभूयोऽन्यज्ञातव्यमवशिष्यते। मनुष्याणां सहस्रेषु कश्चित् तद्सिद्धये। यत तामपि सिद्धानां कश्चिन्मां व्यक्ति तत्त्वतः। भुवि आपो नलो वायो खमणो बुद्धिरेव च। अहङ्कार इति यमे भिन्ना प्रकृतिरष्टधा। अपरियमितस्त्वन्या प्रकृति विद्धि मे परा। जीवभूतं महाबाहो य एदं धार्यते जगत्। एतद्योनिनि भूतानि सर्वाणि त्युपधारयम्। अहं कृष्णस्य जगतः प्रभवः प्रलयस्तथा। मत्तः परन्तरं नान्यः किञ्चिदस्ति धनञ्जय। मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव। रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्यः। प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नुषु। पुण्यो गन्धः पृथिव्यां च तेजस्यास्मि विभावसो। जीवनं सुरभूतेषु तपश्चास्मि तपस्वीषु। बीजं मां सर्वभूतानां विद्धि प्रार्थ सनातनम्। बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहम्। बलं बलवतां चाहं कामरागविवर्जितः। धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ। एतैव सात्विका भावा राजसा तामसाश्चे। मत्त एवेति तान् विद्धि न त्वहं तेषु ते मयि। देवीर्गुणामयैर्भावरेभिः सर्वमिदं जगत्। मोहितं नाभिजानाति मामेभ्यः परमव्ययम्। देवी ईशा गुणमयी मम माया दुरत्यया। मामे वै प्रपद्यन्ते मायामेतान्तरन्ति ते। न मां दुष्कृतिनो मूढा प्रपद्यन्ते नराधमा। मायया पौरुतज्ञाना आसुरं भावमाश्रितः। चतुर्विधा भजन्ते मां जना सुकृतिनोऽर्जुन। आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ। तेषां ज्ञानी नित्ययुक्ता एकभक्ति विशिष्यते। प्रियो हि ज्ञानिनोत्यर्थमहं स च मम प्रियः। उदारा सर्वैवैते ज्ञानित्वामेव मे मतम्।
आस्थित स हि युक्तात्मा मामिवानुत्तमां गतिम् बहूनां जन्मनामन्ते ज्ञानवात्मा प्रपद्यते वासुदेवः सर्वमिति स महात्मा सुदुर्लभः कामस्तेति हतज्ञानं प्रपद्यते न देवता तं तं नियममास्ताय प्रकृत्या नियता स्वया यो यो यां यां तनुभक्तः श्रद्धया चित्तुमिच्छति तस्य तस्याचलं श्रद्धां तामेव विदधाम्यहम् श्रद्धया युक्तः तस्याराधनमीहते लभते च ततः कामान् मय्येव विहितान् हितान् अन्तवन्तु फलं तेषात्यद्भवत्यल्पमेधसाम् देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तं व्यक्तिमापन्नं मन्यन्ते मम बुद्धय परं भावमजानन्तो ममाव्ययमनुत्तमम् नाहं प्रकाशे सर्वस्य योगमाया समावृतम् मूढोऽयं नाभिजानाति लोको मामजमव्ययम् वेदाहं समतीतानि वर्तमानानि च अर्जुन भविष्याणि च भूतानि मां तु वेद न कश्चन इच्छाद्वेषसमुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप एषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ता भजन्ते मां दृढव्रताः जरामरणमोक्षाय मामाश्रित्य यतन्ति ते ब्रह्म तद्विदु कृत्स्नम् अध्यात्मं कर्म चाखिलम् साधिभूतादिदैवं मा साधियज्ञं चैविदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानविज्ञानयोगो नाम सप्तमोऽध्याय। श्री गोपाल कृष्ण महाराज की जय। श्री परमात्मने नमः। अथ अष्टमोऽध्याय। अर्जुन उवाच किं तद्ब्रह्म किमध्यात्मं किं कर्म पुरुषोत्तम अधिभूतं च किं प्रोक्तम् अधिदैवं किमुच्यते अधियज्ञ कथं कोत्र देस्मिन् मधुसूदन प्रयाणकाले च कथं नियोऽसि नियतात्मभिः श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभावोऽध्यात्ममुच्यते भूतभावोद्भवकरो विसर्ग कर्म संज्ञितम् अधिभूतं क्षरो भावः पुरुषश्चादिदैवतम् अधियज्ञोऽहमेवात्र देहे देहभूतावरम् अन्तकाले च मामेव स्मरन् मुक्त्वा कलेवरम् यपयाति समद्भावं याति नास्तत्र संशयः यं यं वापि स्मरन् भावं त्यजतन्ते कलेवरम् तं तमेवेति कौन्तेय सदा तद्भावभाविता तस्मात् सर्वेषु कालेषु मामनुस्मरयुध्य च मय्यर्पितो मनोर्बुद्धिः मामेव शस्य संशयः अभ्यासयोगयुक्तेन चेतसा नान्यगामिना परमं पुरुषं दिव्यं याति पार्थार्चिन्तयन् कविं पुराणमनुशासितार मनोरणीयां स्मरनुस्मरद्य सर्वस्य दातारमचिन्त्यरूपमादित्यवर्ण तमसः परस्तात् प्रयाणकाले मनसाचलेन भक्त्या युक्तो योगबलेन चैव योर्मध्ये प्राणमावेश सम्यक् सतं परं पुरुषमुपैति दिव्यम् यदक्षरं वेदविदो वदन्ति विश्यन्ति यद्यतयो वीतरागाः यद्दिशन्तु ब्रह्मचर्यचरन्ति तत्ते पदं संग्रहेण प्रवक्ष्ये सर्वद्वाराणि संयम्य मनोहृदि निरुध्य च मृत्नध्यायात्मनः प्राणमस्तितो योगधारय ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयाति जन्देहः स याति परमां गतिम् अनन्यचेता सततं यो मां स्मरति नित्यशः तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः मामुपेत्य पुनर्जन्म दुःखालयमशाश्वतम् नाप्नुवन्ति महात्मानं संसिद्धि परमां गतिम् अब्रह्म भुवनाल्लोका पुनरावर्तिनोऽर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्तमहर्यद्ब्रह्मणो विदु रात्रियुग
सहस्रान्ता ते होरात्रविदो जना अव्यक्ताद्व्यक्तय सर्वः प्रभवत्यहरागमे रात्र्यागमे प्रलीयन्ते तत्रैवाद्व्यक्तसंज्ञके भूतग्राम सैवायं भूत्वा भूत्वा प्रलीयते रात्र्यागमे वश पार्थ प्रभवन्त्यहरागमे परतस्मात् भावन्योद्व्यक्तो व्यक्तात् सनातनः यः सर्वेषु भूतेषु नश्यस्तो न विनश्यति अव्यक्तोऽक्षर इत्युक्तस्तमाहुः परमां गतिम् यं प्राप्य न निवर्तन्ते तद्धाम परमं मम पुरुषः स परपार्थ भक्त्या लभ्यस्त्वनन्यया येषान्तस्तानि भूतानि येन सर्वमिदं ततं यत्र काले त्वनावृत्तिम् आवृत्तिं चैव योगिनः प्रयाता यान्ति तं कालं वक्ष्यामि भरतर्षभ अग्निर्ज्योतिरः शुक्ल षण्मासा उत्तरायणम् तत्र प्रयाता गच्छन्ति ब्रह्म ब्रह्मविदो जना धूमो रात्रि तथा कृष्ण षण्मासा दक्षिणायनम् तत्र चान्द्रमसं ज्योति योगी प्राप्य निवर्तते शुक्लकृष्णे गतिहेते जगतः शाश्वते मते एकया यातनावृत्ति मन्यया वर्तते नैते पुनः श्रुति पार्थजानन् योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जन वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत्पुण्यफलं प्रदिष्टम् अत्येति तत्सर्वविधं विदित्वा योगी परं स्थानमुपैति चाद्यम् इति श्रीमद्भगवद्गीतासु सुपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अक्षरब्रह्मयोगो नामाष्टमोऽध्यायः श्रीगोपालकृष्ण महाराज की जय। श्रीपरमात्मने नमः। अथ नवमोऽध्याय। श्रीभगवानुवाच इदं तु ते गुह्यतमं प्रवक्ष्याम्यनसूयवे ज्ञानं विज्ञानसहितं ये ज्ञात्वा मोक्षसे शुभा राजविद्या राजगुह्यं पवित्रमिदमुत्तमम् प्रत्यक्षावगमं धर्म्यं सुसुखं कर्तुमव्ययम् अश्रद्धदाना पुरुषा धर्मस्य परन्तप अप्राप्य मां निवर्तन्ते मृत्यो संसारवर्त्मनि मया ततस्मिदं सर्वं जगद्व्यक्तमूर्तिना मस्तानि सर्वभूतानि न चाहं तेष्वस्थिता ततमस्तानि भूतानि पश्यमि योगमैश्वरम् भूतपूर्णं च भूतस्थो ममात्मा भूतभावना यथाकाशस्थितो नित्यं वायुः सर्वत्र भौमः तथा सर्वाणि भूतानि मस्तानीत्युपधारयम् सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकाम् कल्पक्षये पुनस्तानि कल्पादो विसृजाम्यहम् प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः भूतग्राममिमं कृष्णमवशं प्रकृतिवशात् न च मां तानि कर्माणि निबध्नन्ति धनञ्जय उदासीनमसक्तं तेषु कर्मसु मया दीक्षेण प्रकृतिः सूयते सचराचरम् हेतूनानेव कौन्तेय जगद्विपरिवर्तते अवजानन्ति मां मूढा मानुषीं तनुमाश्रितम् परं भावमजानन्तो मम भूतमहेश्वर मोघाशा मोघकर्माणो मोघज्ञानाविचेतसः राक्षसीमासुरीं चैव प्रकृतिमोहिनिश्रिताम् महात्मानस्तु मां पार्थ दैवी प्रकृतिमाश्रितः भजन्ते नन्यमनसो भूत्वा ज्ञात्वा भूतादिमव्ययम् सततं कीर्तयन्तो मां यतन्तश्च दृढव्रतः नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतोमुखम् अहं क्रतुरहं यज्ञः स्वदाहमहमौषधम् मन्त्रोऽहमहमेवाज्यमहमग्निरहमृतम् पितामहस्य जगतो माता धाता पितामह वेद्यं पवित्रमोङ्कारं रक्षामयुजुरेव च गतिर्भर्ता प्रभो साक्षी निवास शरणं सुहृत् प्रभव प्रलयस्थानं निधानं विधुमव्ययम् तपम्यहमहं वर्षं निगृहाम्यं सृजामि च अमृतं चैव मृत्युश्च सदा सच्चाहमर्जुन त्रैविद्या माम सोमपापूतपापा यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकमश्नान्ति
दिव्यान् दिवि देव भोगान् तीतं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्यमर्तलोकं विशन्ति एवं त्रयी धर्ममनं प्रपन्नं गतागतं कामकामा लभन्ते अनन्याश्चिन्तयन्तो मां ये जना परिपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् येऽप्यन्यदेवता भक्ता यजन्ते श्रद्धयान्वितः तेऽपि मामेव कौन्तेय यजन्त्य विधिपूर्वकम् अहमि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मामभिजानन्ति तत्त्वेनातस्य वन्ति ते यान्ति देवव्रता देवान् पितॄन् यान्ति पितृव्रतः भूतानि यन्ति भूते च यन्ति मध्याजिनोऽपि पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्त्यो प्रवृत्तम् अश्नामि प्रयत्नात्मनो यत्करोषि यदश्नासि यज्जुहोषि ददासि यत् यत्तपस्यसि कौन्तेय तत्कुरुष्व मदर्पणम् शुभाशुभफलैरेवं मोक्षसे कर्मबन्धने सन्न्यासयोगयुक्तात्मा विमुक्तो मामुपश्यसि समोहं सर्वभूतेषु न मे द्वेषोऽस्ति न प्रियः य भजन्ति तु मां भक्त्या मयि ते तेषु चाप्यहम् अपि चेत्सु दुराचारो भजते माम् अनन्यभाक् साधुरेव समन्तव्यं सम्यक् वसतो हि स क्षिप्रं भवति धर्मात्मा शश्वच्छान्तिं निगच्छति कौन्तेय प्रतिजानीहि न मे भक्त प्रणश्यति मामि पार्थ व्यपाश्रित्य येऽपि स्युः पापयोनयः स्त्रियो वैशास्ता शूद्रास्तेऽपि यन्ति परां किं गतिम् पुनः ब्रह्मणा पुण्या भक्ता राजर्षयस्तथा नित्यं सुखं लोकमिमं प्राप्य भजस्व माम् मन्मना भव मद्भक्तो मध्याजी मां नमस्कुरु मामेवश्यसि युक्तेव आत्मानं मत्परायण इति श्रीमद्भगवद्गीतासु सुपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे राजविद्या राजगुह्यं योगो नाम नवमोऽध्यायः। श्री गोपाल कृष्ण महाराज की जय। श्री परमात्मने नमः। अथ दशमोऽध्याय। श्री भगवानुवाच भूय एव महाबाहो शृणु मे परमं वचः यत्तेऽहं प्रियमाणाय वक्ष्यामि तकाम्यहम् न मे विदुः सुरगणः प्रभवं न महर्षयः अहमादिदेवानां महर्षीणां च सर्वशः यो मामजमनादिं च वेत्ति लोकमहेश्वरम् असम्मूढसमर्थेषु सर्वे पाप्य प्रलुप्यते बुद्धिर्ज्ञानं सम्मोह क्षमा सत्यं दमः शमः सुखं दुःखं भवो भावो भयं च भयमेव च अहिंसा समता तुष्टिस्तपोदानं यशो यशः भवन्ति भावभूतानां मत एव पृथग्विदाः महर्षय सप्त पूर्वे चत्वारो मनवस्तथा मद्भावा मानसा जाता येषां लोकमिमां प्रजा एतां विभूतिं योगं च मम यो वेत्ति तत्त्वतः सोऽविकम्पेन योगेन युज्यते नात्र संशयः अहं सर्वस्य प्रभो मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधा भावसमन्वितम् मच्चित्ता मद्गतप्राणा बोधयन्तः परस्परं कथयन्तश्च मां नित्या तुष्यन्ति च रमन्ति च तेषां सततयुक्तानां भजतां प्रीतिपूर्वकम् ददामि बुद्धियोगं तं येन मामुपयान्ति ते तेषामेवानुकम्पार्थमहमज्ञानजं तमः नाशयाम्यात्मभावस्तो ज्ञानदीपेन भास्वता अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यमादिदेवमजं विभुम् औस्त्वां ऋषय सर्वे देवर्षिर्नारदस्तथा असितो देवलो व्यास स्वयं चैव ब्रवीषिमि सर्वमेतदृतं मन्ये यन्मां वदिसि केशव न हि ते भगवन् वेत्ति विदुर्देवान् दानवान् स्वयमेवात्मनात्मानं व्यथ्यत्वं पुरुषोत्तम भूतभावानुभूतेषु
देव देव जगत्पते वक्तुर्महर्षशेषेण दिव्याह्यात्मविभूतयः याभि विभूतिभिर्लोकान् निमस्त्वं व्यक्ततिष्ठति कथं विद्यामहं योगिं स्वां सदा परिचिन्तयन् केषु केषु च भावेषु चिन्तोऽसि भगवन्मया विस्तरेणामनो योगं विभूतिं च जनार्दन भूय कथय तृप्तिः शृण्वतो नास्ति मे वृतम् श्रीभगवानुवाच हन्तते कथयिष्यामि दिव्यात्मविभूतयः प्राधान्यतः कुरु श्रेष्ठ नश्यन्तो विस्तरश्च मे अहमात्मा गुडाकेश सर्वभूताशयस्थितः अहमादिश्च मध्यं च भूतानामन्त एव च आदित्यानामहं विष्णुर्ज्योतिषां रविरंशुमान् मरीचिर्मरुतामस्मि नक्षत्राणामहं शची वेदानां सामवेदोऽस्मि देवानामस्मि वासवः इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतसा रुद्राणां शङ्करश्चास्मि वित्तेषो यक्षरक्षसा वसूनां पावकश्चास्मि मेरुशिखरिणामहम् पुरोदशां च मुख्यं मां विद्धि पार्थ बृहस्पतिं सेनानीनां स्कन्दः सरसामस्मि सागरः महर्षीणां भृगुरहं गिरामस्मेकमक्षरम् यज्ञानां जपयोऽस्मि स्थावराणां हिमालयः अश्वत्थ सर्ववृक्षाणां देवर्षीणां च नारद गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः उच्चैश्रवसमस्वानां विद्धि माममृतोद्भवम् ऐरावतं गजेन्द्राणां नराणां च नराधिपः आयुधानामहं वज्रं धेनूनामस्मि कामधु प्रजनश्चास्मि कन्दर्पः सर्पाणामस्मि वासुकी अनन्तश्चास्मि नागानां वरुणो यादसामहम् पितॄणां मर्यमा चास्मि यमसंयमतामहम् प्रह्लादश्चास्मि दैत्यानां कालकलयतामहम् मृगाणां च मृगेन्द्रो वैनतेयश्च पश्चिमः पवनपवतामस्मि रामः शस्त्रभृतामहम् यशाणां मकरश्चास्मि श्रोत्रसामस्मि जाह्नवी सर्गाणामादिरन्तश्च मध्यं चैवाहमर्जुन अध्यात्मविद्याविद्यानां वादप्रवदतामहम् अक्षराणामकारोऽस्मि द्वन्द्वसामासिकस्य च अहमेवाक्षयकालो दाताहं विश्वतोमुखम् मृत्यु सर्वहरश्चाहम् उद्भवश्च भविष्यताम् कीर्ति श्रीवाच नारीणां स्मृतिर्मेधा धृतिक्षमा बृहत्साम तथा साम्नां गायत्री छन्दसामहम् मासानां वर्गशीर्षोऽहं ऋतूनां कुसुमाकरः यूतं चलयतामस्मि तेजस्तेजस्विनामहम् देवोऽस्मि व्यवसायोऽस्मि सत्त्ववतामहम् वृष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जय मुनीनामप्यहं व्यासः कवीनामुषुना कवि दण्डोदमयतामस्मि नीतिरश्मि जिगीषता मौनं चैवास्मि गुह्यानां ज्ञानं वदामहम् यच्चापि सर्वभूतानां बीजं तदहमर्जुन न तदस्ति विना यश्चान्मया भूतचराचरम् नान्तोऽस्ति मम दिव्यानां विभूतीनां परन्तप एष तुद्दिशतः प्रोक्तो विभूतिविस्तरो मया यद्यद्विभूतिमस्सत्त्वं श्रीमदोर्जितमेव वा तत्तदेवावगच्छ त्वं मम तेजोषि सम्भव अथवा वो नैतेन किं नातेन तवार्जुन विष्टभ्यामिदं कृष्णमेकाक्षेण स्थितो जगत् इति श्रीमद्भगवद्गीतासु सुपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विभूतियोगो नाम दशमोऽध्यायः। श्री गोपाल कृष्ण महाराज की जय। अथ एकादशोऽध्याय श्री परमात्मने नमः। अर्जुन उवाच मदनुग्रहाय परमं गुह्यमध्यात्मसौज्ञितम् यत्त्वयुक्तं वचस्तेन मोहोऽयं विगतो मम भवाप्ययो हि भूतानां श्रुतविस्तरशो मया तत्र कमलभद्राक्ष महात्म्यमपि च व्ययम् एवमेत्यदथा तत्त्वमात्मानं परमेश्वर दृष्टमिच्छामि ते रूपम् ऐश्वरं पुरुषोत्तमम् मन्यसे यदि तच्छक्यं मया द्रष्टुमिति प्रभो योगेक्षरं ततो मे तं दर्शयात्मानं भव्यम्। श्रीभगवानुवाच पश्य मे पार्थरूपाणि शतशोतसहस्रश नानाविधानि दिव्यानि नानावर्णाकृतानि
सुकाणि च पश्चान्दित्वान् वसुमृद्वान् अश्विनो मरुतस्तथा बहून्यदृष्टपूर्वाणि पश्यश्चर्याणि भारत इहैकस्तं जगत्कृत्स्नं पश्चाद्य सचराचरम् मम देहे गुणाकेश यस्यान्य दृष्टमिष्यसि न तु मां शक्यसे द्रष्टुमनेनैव स्वचक्षुषा दिव्यं ददामि ते चक्षु पश्यामि योगमैश्वरम् संजय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वर अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणं दिव्यानेकोदतायुधम् दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयं देवम् अनन्तो विश्वतोमुखम् दिवि सूर्यसहस्रस्य भवेद्योगपदुत्थिता यदि भासदृशि साक्षात् भासतस्य महात्मनः तत्रैकस्तं जगत्कृत्स्नं प्रविभक्तमनेकदा अपश्य देवदेवस्य शरीरे पाण्डवस्थितः ततः स विस्मयाविष्टो रुष्टरोमा धनञ्जय प्रणम्य शिरसा देवं कृतं जलिरभाषत अर्जुन उवाच पश्यामि देवांस्तव देवदेहे सर्वांस्तथा भूतविशेषसङ्घाः ब्राह्मणमीशं कमलासनस्थं ऋष्येश सर्वं दुर्गं च दिव्यम् अनेकबाहूदरवक्त्रनेत्रं पश्यामि त्वां सर्वतोऽनन्तरूपम् नान्तं न मध्यं न पुनस्तवादी पश्यामि विश्वेश्वर विश्वरूपम् किरीटिनं गदिनं चक्रिणं च तेजो राशिं सर्वतो दीप्तिमन्तम् पश्यामि तां दुर्निरीक्षं समन्तादित्यानरकादितिमप्रमेय त्वमक्षरं परमं वेदितव्यं त्वमस्य विश्वस्य परं निदानम् त्वमव्ययं शाश्वतधर्मगुप्ता सनातनस्थं पुरुषो मतो मे अनादिमध्यं तमनन्तवीर्यम् अनन्तबाहुं शशिसूर्यनेत्रम् पश्यामि तां दीप्तहुताशवस्त्रं स्वतेजस विश्वमिदं तपन्तम् द्यावा पृथिव्योरिदमन्तरं हि व्याप्तं त्वयैकेन दिशश्च सर्वा दृष्टाद्भुतं रूपमुग्रं तवेदं लोकत्रयं प्रव्यथितं महात्म्यम् अमीहि त्वां सुरसङ्गा विशन्ति केचिद्भीता प्राञ्जलयो गृह्णन्ति स्वस्ति युक्ता महर्षि सिद्धसङ्गा स्तुवन्ति त्वं तुष्टिभिः पुष्कलाभिः स्वस्ति इत्युक्ता रुद्रादित्या वसो ये च साध्या विश्वेषु नो मरुतचोष्मपाश्च गन्धर्वयक्षासुरसिद्धसङ्गा विशन्ति ते तां विस्मिताश्चैव सर्वे रूपं महत्ते बहुवक्त्रनेत्रं महाबाहो बहुबाहुरुपादम् बहुदरं बहुदृष्टाकरालं दृष्टालोका प्रव्यथितान्तरातथाहम् नवपुरुषं दीप्तमनेकवर्णं व्यात्ताननं दीप्तविशालनेत्रम् दृष्टाहितं प्रव्यथितान्तरात्मा द्युतिनविन्द्यति समं च विष्णु द्रष्टाकरालानि च ते मुखानि दृष्ट्वैव कालानलसन्निभानि ईशो न जाने न लभेत शर्मा प्रसिद्धदेवी स जगन्निवास अमी च त्वां धृतराष्ट्रस्य पुत्रा सर्वे सहेवावनिपालसङ्घे भीष्मो द्रोणसुतपुत्रस्तथासो सास्मदीयोरपियोधमुखे वक्त्राणि ते त्वरमाना विशन्ति द्रष्टाकरालानि भयानकानि केचित् विलग्ना दशनान्तरेषु सदृश्यते सुमृतेरुत्तमागे यथा नदीनां बहवोऽम्बुवेगा समुद्रमेवाभिमुखा द्रवन्ति तथा तवामि नरलोकवीरा विशन्ति वस्त्राण्यभिजलद्भिः यथा प्रदीप्तं ज्वलनं पतङ्गा विशन्ति नाशाय समृद्धवेगा तथैव नाशाय विशन्ति लोकास्तवन्ति वक्त्राणि समुद्धवेगा शीघ्रसमानसमन्ता लोकान् समग्नान् वदने ज्वलद्भिः तेजोभिरापूर्य जगत्समग्रं भासस्तवोग्रा प्रतिपन्ति विष्णु अज्ञायिमेको भवानुग्ररूपो नमस्तु ते देववर प्रसीद विज्ञातुमिच्छामि भवन्तमाद्यं न हि प्रजानामि तव प्रवृत्तिम् श्रीभगवानुवाच कालोऽस्मि लोकक्षयकृत् प्रवृद्धो लोकान् समाहर्तुमिह प्रवृत्त बुद्धिभेदं न भविष्यति सर्वे वस्थिता प्रत्यनीकेषु योधा
तस्मात् त्वमुत्तिष्ठ यशो लभस्व जित्वा शत्रुन् भुङ्क्ष राज्यं समृद्धम् मयैव ते निहता पूर्वमेव निमित्तमात्रं भवे सर्वेसाचि द्रोणं च भीष्मं च जयद्रथं च कर्णं तथान्यानपि योधवीरान् मया हतस्त्वं ते मामतिष्ठ युद्धस्य जितासि रणे सपन्नम् संजय उवाच एतच्छ्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेपमान किरीटी नमस्कृता भूयैवा कृष्णा सगद्गदभीतभीतं प्रणम्य अर्जुन उवाच स्थाने ऋषिकेश तव प्रकीर्त्या जगत्प्रवृष्यत्यनुरज्यते च रक्षसि भीतानि निशूद्रवती सर्वे नमस्यन्ति च सिद्धसङ्गः कस्माश्च तेन नमिरन्महात्मन् गरीयसे ब्रह्मणोऽप्यादिकत्रे अनन्तदेवीश जगन्निवास त्वमक्षरं सदसत्तत्परं यत् त्वमादिदेव पुरुषपुराण त्वमस्य विश्वस्य परं निधानम् वेत्तासि वेत्तं च परं च धाम त्वया तं विश्वमनन्तरूपम् वायुर्यमोऽग्निर्वरुणशशाङ्क प्रजापतिस्त्वं प्रपीतामहश्च नमो नमस्तेस्तु सहस्र कृत्वा पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्तादत पृष्ठतस्ते नमस्तु ते सर्वत एव सर्व अनन्तवीर्यमितविक्रमस्तं सर्वसमाप्नोषि ततोऽसि सर्वे सखेति मत्वा प्रसभं यदुक्तं हे कृष्ण हे यादव हे सखेति अजानता महिमानं तवेद मया प्रमादात् प्रणयेन वापि यच्चावहासार्थमसत्कृतोऽसि विहारशय्यासनभोजनेषु एको तवाप्यच्युततश्चमस्वं तस्मात् मयि त्वां मम प्रमेव पितासि लोकस्य चराचरस्य त्वमस्य पूज्यस्य गुरुर्गरीयान् न त्वत्समस्याभिधिककृतोऽन्या लोकत्रयस्य प्रतिमा प्रभाव तस्मात् प्रणम्य प्रणिधाय कायं प्रसादयित्वा महमीशमिड्यम् पितेव पुत्रस्य सखेव सख्यो प्रियप्रियायासिदेव सोढुम् अदृष्टपूर्वं हृषितोऽस्मि दृष्ट्वा भयेन च प्रव्यथितं मनो मे तदेव मे दर्शय देवरूपं प्रसीददेवी स जगन्निवास किरीटिनं गदिनं चक्रहस्तमिच्छामि त्वां द्रष्टुमहं तथैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भविष्यभूत श्रीभगवानुवाच मया प्रसन्नेन तवार्जुनेदं रूपं परं दर्शितमात्मयोगात् तेजोमयि विश्वमनन्तमाद्यं यन्मे त्वन्नेन न दृष्टपूर्वम् न वेदयज्ञाधर्णैर्न दानैर्न च क्रियाभिर्न तपोभिरुग्रैः एवं रूप शक्य अहं नृलोके दृष्टां तदन्येव कुरु प्रवीर मा ते व्यथा मा च विमूढभावो दृष्ट्वा रूपं घोरमिद्रुममेदम् विपरीतमाना पुनस्तं तदेव मे रूपमिदं प्रपश्य संजय उवाच इत्यर्जुनं वासुदेवस्तथोक्त्वा स्वकं रूपं दर्शयामास भूयः आश्वसयामास स भीतमेनं भूत्वा पुनः सौम्यवपुर्मात्मा अर्जुन उवाच दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन इदानीमस्मि संवृतं सचेता प्रकृतिगतः श्रीभगवानुवाच सुदुर्दर्शमिदं रूपं दृष्टवानसि यन्मम देवा पश्य रूपस्य नित्यदर्शनकाङ्क्षया नाहं वेदैर्न तपसा न दानेन च जया शक्यमाविदो दृष्टवानसि मां यथा भक्त्या त्वनन्यया शक्य अहमेवं विधोऽर्जुन ज्ञानं दृष्टं च तत्त्वेन प्रवेष्टुं च परं तप मत्कर्म कृन्मत्परमो मद्भक्तसङ्गवर्जितः निर्वैरसर्वभूतेषु एष मामेति पाण्डव इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विश्वरूपदर्शनयोगो नाम एकादशोऽध्यायः श्रीगोपालकृष्ण महाराज की जय। अथ द्वादशोऽध्याय अर्जुन उवाच
एवं सततयुक्ताये भक्तास्त्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमः। श्रीभगवानुवाच मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेतास्ते मे युक्ततमा मताः। ये त्वक्षरमनिर्देश्यमव्यक्तं पर्युपासते सर्वत्र गमचित्तं च कूटस्थमचलं ध्रुवम्। संयम्येन्द्रियग्रामं सर्वत्र समबुद्धय ते प्राप्नुवन्ति मामेव सर्वभूतहिते रसाम्। क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहवद्भिरवाप्यते। ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्यानेव योगेन मां ध्यायन्त उपासते। तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मया वेशितचेतसाम्। मय्येव मन आधस्व मयि बुद्धिं निवेशय निवसिष्यसि मय्येव अत ऊर्ध्वं न संशयः। अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो ममिष्यं तु धनञ्जय। अभ्यास्यप्यसमर्थोऽसि मत्कर्म परमो भव मदल्पमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि। अथैतदप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागं ततः कुरु यथात्मवान्। श्रेयो हि ज्ञानमभ्यासात् ज्ञानाध्यानं विशिष्यते ध्यानात् कर्मफलत्यागस्त्यागश्चान्तिरनन्तरम्। अद्वैष्टा सर्वभूतानां मैत्रकरुणैव च निर्ममो निरहङ्कारः समदुःखसुखसमः। सन्तुष्ट सततं योगी यतात्मा दृढनिश्चय मय्यार्पितो मनोर्बुद्धिः यो मद्भक्तः स मे प्रियः। यस्मान्नो द्विजते लोको लोकान्नो द्विजते च य हर्षामर्षभयोदेगै मुक्तो यो स च मे अनपेक्ष प्रियः। शुचिर्दक्ष उदासीनो गतव्यतः सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः। यो न रुष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभपरित्यागी भक्तिमान्यः स मे प्रियः। समशत्रौ च मित्रे च तथा मानापमानयोः शीतोष्णसुखदुःखेषु समसङ्गविवर्जितः। तुल्यनिन्दा स्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतः स्थिरमतिः भक्तिमान्यः प्रियो नरः। हेतुधर्म्यामृतमिदं यथोक्तं पर्युपासते श्रद्धानामत्परमा भक्तास्तेऽतीव मे प्रियः। इति श्रीमद्भगवद्गीता सुपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशोऽध्यायः। श्रीगोपालकृष्ण महाराज की जय। श्री परमात्मने नमः। अथ त्रयोदशोऽध्याय। श्री भगवानुवाच इदं शरीरं कौन्तेय क्षत्रमित्यभिधीयते एतद्यो वेति तं प्राहुर्क्षेत्रज्ञ इति तद्विद्। क्षत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत क्षेत्रज्ञयो ज्ञानं यत्तज्ज्ञानं मतं मम। तत्क्षेत्रं यच्च यादृक् च यद्विकारी यतश्च यत् स च यत्प्रभावस्य तत्समासेन मे शृणु। ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदच्चैव हेतुमद्भिः विनिश्चिते। महाभूतान्यहङ्कारो बुद्धिरव्यक्तमेव च इन्द्रियाणि दशेकं च पञ्चचेन्द्रियगोचरम्। इच्छा द्वेष सुखं दुःखं सङ्गातश्चेतना धृतिः एतत्क्षेत्रसमासेन सविकारमुदाहृतम्। अमानित्वमदम्बित्वमहिंसा शान्तिरार्जवम् आचार्योपासनं शौचं स्थेयमात्मविनिग्रहम्। इन्द्रियार्थेषु वैराग्यमनहङ्कार एव च जन्म मृत्यु जरा व्याधि दुःखदोषानुदर्शनम्। असक्तिरनविष्वङ्ग पुत्रदार गृहादिषु नित्यं स नित्यं च समतीतस्त्वात्मिष्टानिष्टपपत्तिषु। मयि चानन्ययोगेन भक्तिरव्यभिचारिणी विविक्ता देशसेवित्वा मरति जनसंसिद्धा।
अध्यात्मज्ञान नित्यत्वं तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानमिति प्रोक्तम् अज्ञानम् एततोऽन्यथा ज्ञेयं यत्तत् प्रवक्ष्यामि यज्ञात्वा मृतमश्नुते अनादिमत्परं ब्रह्म न सत्तत् न सदुच्यते सर्वतः पाणिपादं तत्सर्वतोक्षि शिरोमुखम् सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् असक्तः सर्वभूतैव निर्गुणं गुणभोक्तृ च बहिरन्तश्च भूतानाम् अचरं चरमेव च सूक्ष्मत्वात् विज्ञेयं दूरस्थं चान्तिके च अविभक्तं च भूतेषु विभक्तमिव च स्थितम् भूतवर्तु च तज्ज्ञेयं ग्रासिष्णु प्रभविष्णु च ज्योतिषामपि तज्ज्योतिस्तमस परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य इति विष्टितम् क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः मद्भक्ता एतद्विज्ञाय मद्भावाय उपपद्यते प्रकृतिं पुरुषं चैव विद्यनादि उभावपि विकारस्य गुणश्चैव विद्धि प्रकृतिसम्भवा कार्यकरणकर्तृत्वे हेतु प्रकृतिरुच्यते पुरुष सुखदुःखानां प्रकृते हेतुरुच्यते पुरुष प्रवृत्तिस्थो हि भुङ्क्ते प्रकृतिसान् गुणाः कारणगुणसङ्गोष्य सदा सत्यो निजन्मसु उपद्रष्टानुमन्ता च भर्ता भोक्ता महेश्वर परमात्मेति चाप्युक्तो देहेऽस्मिन् पुरुषः परः य एवं वेत्ति पुरुषं प्रकृतिं च गुणैः सह सर्वथा वर्तमानोऽपि न स भूयोऽपि जायते ध्यानेनात्मनि पश्यन्ति केचिदात्मानमात्मना अन्ये साङ्ख्येन योगेन कर्मयोगेन चापरे अन्यत्वेवमजानन्तः श्रुत्वानेभ्यो उपासते तेऽपि चातितरन्त्येव मृत्युश्रुतिपरायणाः यावत् सञ्जायते किञ्चित् सत्त्वं स्थावरजङ्गमम् क्षेत्रक्षेत्रज्ञसंयोगात् तद्विद्धि भरतर्षभ समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरम् विनाशयित्वा विनाशन्तं यः पश्यति स पश्यति समं पश्यन् सर्वत्र समवस्थितमीश्वरम् न हि नश्चात्मनात्मानं ततो याति परं गतिम् प्रकृतेव च कर्माणि क्रियमाणानि सर्वशः यः पश्यन्ति तदात्मानं कर्तार स पश्यति यदा भूतपृथग्भावमेकस्तमनुपश्यति तत एव च विस्तारं ब्रह्म सम्पद्यते तदा अनादित्वात् निर्गुणत्वात् परमात्मायमव्ययम् शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते यथा सर्वगतं सूक्ष्मादाकाशं न पलिप्यते सर्वर्थावस्थितो देहे तथात्मानोपलिप्यते यथा प्रकाशयत्येक कृत्स्नं लोकमिमं रवि क्षेत्रं क्षेत्रे तथा कृष्ण प्रकाश इति भारत क्षत्रक्षत्रज्ञयोरेव मन्तरं ज्ञानचक्षुषा भूतप्रकृतिमोक्षं च ये विदुर्यन्ति ते परम् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे क्षेत्रक्षेत्रज्ञविभागयोगो नाम त्रयोदशोऽध्याय। श्री गोपाल कृष्ण महाराज की जय। श्री परमात्मने नमः। अथ चतुर्दशोऽध्याय। श्री भगवानुवाच परं भूय प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमम् ये ज्ञात्वा मुनयः सर्वे परं सिद्धोमितो गतः इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागतः स्वर्गेऽपि नोपजायन्ते प्रलयेन वितन्ति मम योनिर्महद्ब्रह्म तस्मिन् गर्भं ददाम्यहम् सम्भवः सर्वभूतानां ततो भवति भारत सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति याः तासां ब्रह्ममहद्योनिरहं बीजप्रदपितः सत्त्वं रजस्तम इति गुणाः प्रकृतिसम्भवाः निबध्यन्ति महाबाहो देहदेहिनं वैवेयम् तत्र सत्त्वं निर्मलत्वात् प्रकाशकमनामयम् सुखसङ्गेन बद्धन्ति ज्ञानसङ्गेन चानघ रजोरागात्मकं विद्धि तृष्णसङ्गसमुद्भवम् तानि बन्धन्ति कौन्तेय कर्मसङ्गेन देहिनः तमस्त्वज्ञानजं विद्धि मोहनं सर्वदेहिनां प्रमादालस्यनिद्राभिस्तन्नि बन्धन्ति सत्त्वं भारत सुखे संजयति रजः कर्मणि भारत ज्ञानमावृत्ततु तमः प्रमादे सञ्जयस्तु रजस्तमश्चाभिभूय सत्त्वं भवति भारत रजसत्त्वं तमश्चैव तमसत्त्वं रजस्तथा सर्वद्वारेषु देहेऽस्मिन् प्रकाशोपजायते ज्ञानं यदा तदा विद्याद् विवृत्तं सत्त्वं
तमस्तमितुः लोभः प्रवृत्तिरारम्भ कर्मणां शमस्पृहा रजस्येतानि जायन्ते विवृद्धे भरतर्षभ अप्रकाशो प्रवृत्तिश्च प्रमादो मोहेव च तमस्येतानि जायन्ते विवृद्धे कुरु नन्दन यदा सत्त्वे प्रवृद्धे तु प्रलयं याति देहभृत् तदोत्तमविदां लोकान् अमलां रजसि प्रतिपद्यते प्रलयं गत्वा कर्मसङ्गेषु जायते तथा प्रलयस्तमसि मूढयोनिषु जायते कर्मणः सुकृतस्याहो सात्विकं निर्मलं फलम् रजसस्तु फलं दुःखम् अज्ञानं तमसः परम् तत्सत्त्वात् सञ्जायते ज्ञानं रजसो लोभ एव च प्रमादो मोहतमसो भवतो ज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्था मध्ये तिष्ठन्ति राजसः जगन्यगुणवृत्तिस्तादो गच्छन्ति तामसः नान्यं गुणेभ्यः कर्तारं यदा द्रष्टानुपश्यति गुणेभ्यश्च परं वेति मद्भावं सोऽधिगच्छति गुणानेतानतीत्यत्रीन् देहि देहसमुद्भवान् जन्म मृत्युजरा दुःखे विमुक्ते मृतुमुच्यते अर्जुन उवाच कैलिङ्गेऽस्मिन् गुणानेतानतीतो भवति प्रभो किमाचार कथं चेतां स्त्रीगुणानतिवर्तते श्रीभगवानुवाच प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव न द्वेष्टि सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति उदासीनो गुणार्यो न विचाल्यते गुणा वर्तन्ते इत्येव यो तिष्ठन्ति निगते समदुःख सुख स्वस्थ समलोष्टास्मकाञ्चन तुल्यप्रिया प्रियो धीरस्तुल्यनिन्दात्मसंस्कृति मानापमानयोस्तुल्यस्तुल्यमित्रारिपक्षयोः सर्वारम्भ परित्यागी गुणातीत स उच्यते मां च यो विचारेण भक्तियोगेन सेवते सगुणसमुत्थित्वा ब्रह्मभूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाहममृतस्याव्ययस्य च शाश्वतशतधर्मस्य सुकक्षे कान्तिकस्य च इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे गुणत्रयविभागयोगो नाम चतुर्दशोऽध्यायः। श्री गोपाल कृष्ण महाराज की जय। श्री परमात्मने नमः। अथ पंचदशोऽध्याय। श्री भगवानुवाच ऊर्ध्वमूलमदशाखमश्वत्थं प्राहुरव्ययम् छन्दांस्यस्य पर्णानि यस्तं वेद स वेदवित् अदष्ट्वर्ध्वं प्रसृता तस्य शाखा गुणप्रवृद्धा विषयप्रवाला अदस्य मूलानुसज्जतानि कर्माणुबन्धीनि मनुष्यलोके न रूपमस्ये हततोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन छित्त्वा ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूय त्वमेव चाद्यं पुरुषं प्रपद्ये यत् प्रवृत्ति प्रसृता पुराणी निर्माणमोहजितसङ्गदोषाध्यात्मनित्या विनिवृत्तकामा दन्ते विमुक्ता सुखदुःखसंज्ञे गच्छन्ति मूढा पदमव्ययन्त न तद्भासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममेवांशो जीवलोके जीवभूतः सनातनः मनःशिष्टानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयान्ति वायुर्गन्धानि वर्षय श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चाय विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषा यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितम् एतन्तोऽप्यकृतात्मानं नैनं पश्यन्त चेतसा यदादित्यगतं तेजो जगद्भासयतेऽखिलम् यश्चन्द्रमस्य यच्चाग्नो तत्तेजो विद्धि मामकम् कामाविश्यच भूतानि धारयाम्यहमोजसा उष्मामि चौषधी सर्वा सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम् सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनं च वेदेश सर्वैरहमेव वेदो वेदान्तकृद्वेदविदेव चाहम् द्वाविमो पुरुषो लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कुटस्थोऽक्षर उच्यते उत्तमा पुरुषस्त्वन्यः परमात्मेत्युदावृतः यो लोकत्रयमाविश्य बिभर्तव्य
परमेश्वर यस्माक्षरमतीतोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रार्थितः पुरुषोत्तमः यो मामेवमसम्मूढो जानाति पुरुषोत्तमम् स सर्वविद भजति मां सर्वभावेन भारत इति गुह्य तमं शास्त्रमिदमुक्तं मया नघ एतत् बुद्ध्वा बुद्धिमानस्य कृतकृतस्य भारत इति श्रीमद्भगवद्गीतासु सुपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे पुरुषोत्तमयोगो नाम पञ्चदशोऽध्याय। श्री गोपाल कृष्ण महाराज की जय। श्री परमात्मने नमः। अथ षोडशोऽध्याय। श्री भगवानुवाच अभयं सत्त्वसंशुद्धि ज्ञानयोगव्यवस्थितिः दानं दमश्च यज्ञश्च स्वाध्यायस्तपार्जवम् अहिंसा सत्यमक्रोधस्त्यागशान्तिरपैशुनम् दया भूतेषु लोलुप्तं मार्दवहिंसाफलम् तेजक्षमा धृतिशौचमद्रोहो नातिमानिता भवन्ति सम्पदं देवीमपि जातस्य भारत दम्भो दर्पोऽभिमानश्च क्रोधः पारुषमेव च अज्ञानं चाभिजातस्य पार्थ सम्पदमासुरी दैवी सम्पद्विमोक्षाय निबन्धाय सुरीमता माशु च सम्पदं देवीमपि जातोऽसि पाण्डव द्वौ भूतसर्गौ लोकेऽस्मिन् दैव आसुर एव च दैवो विस्तारस्य प्रोक्तः असुरं पार्थ मे शृणु प्रवृत्तिं च निवृत्तिं च जनान् विदुरासुरा न शौचं नापि चाचारो न सत्यं तेषु विद्यते असत्यमा प्रतिष्ठन्ते जगदाहुरनीश्वरम् अपरस्परसम्भूतं किं कामहेतुकम् एतां दृष्टिमवष्टभ्य नष्टात्मानुर्बुद्धय प्रभवन्त्यग्रकर्माणः क्षयाय जगतो हितम् काममाश्रित्य दुष्पूरं दम्भमानमदान्वितः मोहात् कृत्वा सद्ग्रहान् प्रवर्तन्ते शुचिव्रताः चिन्तामपरिमेयाञ्च प्रलयन्तामुपाश्रितः कामोपभोगपरमा एतावदिति निश्चितः आशापाशशतिर्बद्धः कामक्रोधपरायणः ईहन्ते कामभोगार्थमन्यायेनार्थसञ्चयम् इदमद्य मया लब्धमिमं प्राप्स्ये मनोरथम् इदमस्तीदमपि मे भविष्यति पुनर्धनम् असो मया हतः शत्रुर्हनिष्ये च परानपि ईश्वरोऽहं भोगी सिद्धोऽहं बलवान् सुखी अड्योऽपि जनवानस्मि कोऽन्योऽस्ति सदृशो मया यच्छिदास्यामि मोदिष्य इत्यज्ञानविमोहितः अनेकचित्तविभ्रान्ता मोहजालसमावृतः प्रसक्ता कामभोगेषु पतन्ति नरकेषु आत्मसम्भाविताः स्तब्धा धनमानमदान्विताः यजन्ति नाम यज्ञस्ते दम्भेनाविधिपूर्वकम् अहङ्कारं बलं दर्पं कामं क्रोधं च संश्रितः मामात्मप्रदेहेषु प्रदूषन्तो भूषूयः तानहं द्विशत क्रूरान् संसारेषु नराधमान् आसुरीं योनिमापन्ना मूढा जन्मनि जन्मनि त्रिविधं नरकस्येदं द्वारं नाशनमात्मनः विमुक्त कौन्तेय तमोद्वारे स्त्रिभिर्नरः यः शास्त्रविधिमुत्सृज्य वर्तते कामकारतः तस्मात् शास्त्रं प्रमाणन्ते कार्याकार्यव्यवस्थितो इति श्रीमद्भगवद्गीतासु योगशास्त्रे श्रीकृष्णार्जुन संवादे देवासुर संपरिभागयोगो नाम षोडशोऽध्याय। श्री गोपाल कृष्ण महाराज की जय। श्री परमात्मने नमः। अथ सप्तदशोऽध्याय। अर्जुन उवाच ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्वितः तेषां निष्ठान्तु कृष्ण सत्त्वमाहो रजस्तमो। श्रीभगवानुवाच त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजा सात्विकी राजसी चैव तामसी विदितां शृणु। श्रीभगवानुवाच त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजा सात्विकी राजसी चैव तामसी चितितां शृणु। सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत श्रद्धामयं पुरुषो यो यश्रद्धसेव
वस यजन्ते सात्विका देवान् यक्षरक्षांसि राजसः प्रेतान् भूतगणाशान्ये यजन्ते तामसाय अशास्त्रविहितं घोरं तप्यन्ते तपोजनः दम्भाहंकारसंयुक्तो कामरागफलान्वितः कर्षयन्तः शरीरस्थं भूतग्राममचेतसः मां चैवन्तः शरीरस्थं तान् विद्यासुरनिश्चयान् रस्वपि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तपस्तदानं तेषां वेदमिमं शृणु आयु सत्त्वबलारोग्य सुखप्रीतिविवर्धनः रसस्निग्धस्थिरार्द्रया आहारः सात्विकप्रियः कट्वं ललवनातृष्ण तीक्ष्णरुक्षविदायिनः आहारादसंश्लिष्टा दुःखशोकमयप्रदा यातयामं गतरसं भूतिपर्युषितं च यत् उच्छिष्टमपि चामीद्य भोजनं तामसप्रियम् अफलाकाङ्क्षी वीर्यज्ञ विधिदृष्टो य युज्यते यष्टव्यमेविति मनः समाधाय सात्विक अभिसन्धाय तु फलं दम्भार्थमपि चैव यत् युज्यते भरतश्रेष्ठ तं यज्ञं विद्धिराजसम् विधिहीनमसृष्टानं मन्त्रहीनमदक्षिणम् श्रद्धाविरहितं यज्ञं तामसं परिचक्षते देवद्विज गुरुप्राज्ञा पूजनं शौचमार्जवम् ब्रह्मचर्यमहिंसा च शरीरं तपोच्यते अनुद्वेगकरं वाक्यं सत्यं प्रेहितं च यत् स्वाध्यायाभ्यसनं चैव वाङ्मयं तपोच्यते मनःप्रसाद सौम्यत्वं मौनमात्मविनिग्रह भावसंशुद्धिरिक्तेत तपोमानसमुच्यते श्रद्धया परया तप्तं तपस्तत्त्रिविधं अप्राकाङ्क्षी वियुक्ते सात्विकं परिचक्षते सत्कारमान पूजार्थं तपोदम्भेन चैव यत् क्रियते तदिह प्रोक्त राजसं चलमध्रुवम् मूढग्राहेणात्मनो यत् पीडया क्रियते तपः परस्य साधनार्थं वा तत्तामसमुदारतम् दातव्यमिति यद्दानं दीयतेनुपकारिणे देशे काले च पात्रे च तद्दानं सात्विकं यत्तु प्रत्युपकारार्थं फलमुद्दिश्य वा पुनः दीयते च परिक्लिष्टं तद्दानं राजसंस्कृतम् अदेशकाले यद्दानमपात्रे वेश्य दीयते असत्कृतमज्ञातं ॐ तत्तामसमुदारतम् तत्सदिति निर्देशो ब्रह्मणः सुविदस्मृतः ब्रह्मणास्तेन वेदाश्च यज्ञश्च विहिताः तस्मादोमिद्वारुत्य यज्ञदानतपक्रियः प्रवर्तन्ते विधानोक्तं स्तुतं तदित्य ब्रह्मवादिनः न विसन्धाय फलं यज्ञतपः दानक्रियाश्च विविधा क्रियते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च सदित्ये तत्प्रयुज्यते प्रशस्ते कर्मणि तथा स्वशब्दपार्थयुज्यते यज्ञे तपसि दाने च स्थितिः सदिति चोच्यते कर्म चैव तदर्थीय सदित्येवाभिधीयते अश्रद्धया हुतं दत्तं तपस्तप्तं कृतं च यत् असदित्युच्यते पार्थ न च तत्प्रेत्यनो इति श्रीमद्भगवद्गीतासु सुपनिषत्सु ब्रह्मविद्या योगशास्त्रे श्रीकृष्णार्जुन संवादे श्रद्धात्रयविभागयोगो नाम सप्तदशोऽध्याय श्रीगोपालकृष्ण महाराज की जय। श्री परमात्मने नमः। अथ अष्टादशोऽध्याय श्री अर्जुन उवाच सन्न्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुम् त्यागश्च ऋषिकेश पृथ्वकेश निषेधनम् श्रीभगवानुवाच काम्यानां कर्मणां न्यासं सन्न्यासं कवयो विदुः सर्वकर्मफलत्यागं प्राहुस्त्यागं विचक्षणा त्याज्यं दोषवदित्येके कर्म प्राहुर्मनीषिणः यज्ञदानतपकर्म न त्यज्य विधिचापरे निश्चयं शृणु मे तत्र त्यागे भरतसत्तमः त्यागो हि पुरुषव्याघ्र त्रिविध सम्प्रकृतिः यज्ञदानतपकर्म न त्याज्यं कार्यमेव तत् यज्ञोदानतपश्चैव पावनानि मनीषिणः एतान्यपि तु कर्माणि सङ्गं त्यक्त्वा फलानि च कर्तव्यानि ते मे पार्थ निश्चितमतमुत्तमम् नियतस्य तु सन्न्यासः कर्मणो नोपपद्यते तस्य परित्यागस्तामस परिकीर्तितः दुःखमित्येव यत्कर्म कायक्लेशभयादिज सकृत्वा राजसं त्यागं नैव त्यागफलं लभेत् कार्यमित्येव यत्कर्म नियतं क्रियते अर्जुन सङ्गं त्यक्त्वा फलं चैव सत्यागः सात्विको न मतः द्वेष्टकुशलं कर्म कुशलेनानुषज्यते त्यागी सत्त्वसमाविष्टो मेधावी छिन्नसंशयः शरीरेहवृता शक्यं त्यक्तुं कर्माण्यशेषतः यस्तु कर्मफलत्यागी सत्यागित्यभिधीयते अनिष्टमिष्टं मिश्रं च त्रिविधं कर्मणः फलम् भवत्यत्यागिनं प्रीत्य न तु सन्न्यासिनं क्वचित् पञ्चैतानि महाबाहो कारणानि निबोध साङ्ख्यीकृतानि प्रोक्तानि सिद्धये सर्वकर्मणाम् अधिष्ठानं तथा कर्ता करणं च पृथक् विविधाश्च पृथक्चेष्टा दैव चैवत्र पञ्चमः शरीरवाङ्मनोभिर्यत् कर्म प्रारभते नर न्यायं वा विपरीतं वा पश्यन्ते तस्य
तत्रैवं सति कर्तारमात्मानं केवलं तुय पश्यत्यकृतबुद्धित्वात् पश्यति पश्यत्यकृतबुद्धित्वान् न स पश्यति दुर्मति यस्य नाहं कृतो भावो बुद्धिर्यस्य न लिप्यते अथवापि सैमान् लोकान् न हन्ति न निबध्यते ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्मचोदना कर्म कर्तीति त्रिविध कर्म संग्रह ज्ञानं कर्म च कर्ता च त्रिधैव गुणभेदतः प्रोच्यते गुणसंख्यानं यथा वस्तुनुतान्यपि सर्वभूतेषु येनैकं भावमव्ययमीक्षते अविभक्तविभक्तेषु तज्ज्ञानं विद्धि सात्विकम् तत्त्वेन ज्ञानं नानाभावान् पृथक्विधा विद्धि सर्वेषु भूतेषु तज्ज्ञानं विद्धि राजसम् यत्तु कृष्णपदैकस्मिन् कार्यसक्तमहेतुकम् अतत्वार्थवदल्पञ्च तत्तामसमुदाहृतम् नियतं सङ्गरहितमरागद्वेषतः कृतम् अप्लाप्रेप्सुना कर्म एतत् सात्विकमुच्यते यत्तु कामेप्सुना कर्म साहङ्कारेण वा पुनः क्रियते बहुलायास तद्राजसमुदाहृतम् अनुबन्धं क्षयं हिंसाम् अनवेक्ष्य च पौरुषम् मोहादारभ्यते कर्म एतत् तामसमुच्यते मुक्तसङ्गुणं वादी धृत्युस्सा समन्वितः सिद्धो निर्विकारः कर्ता सात्विक उच्यते अनुबन्धं क्षयं हिंसाम् रागी रागी कर्मफलप्रेप्सुर्लब्धो हिंसात्मको शुचि शोकान्विता कर्ता राजस परिकीर्तितः अयुक्त प्राकृत स्तब्ध शठो नैष्कृतिकोलश विषाणी दीर्घसूत्री च कर्ता तामस उच्यते बुद्धिर्भेदं ऋतेश्चैव गुणतः शिविदं शृणु प्रोच्यमानं शेषेण पृथक्तेन धनञ्जय प्रवृत्तिं च निवृत्तिं च कार्याकार्ये भयाभये बन्धं मोक्षं च यावीति बुद्धिस्था पार्थ सात्विकी या तु धर्मकामार्था यया धर्ममधर्मं च कार्यं च कार्यमेव च अयतावत् प्रजानाति बुद्धिस्था पार्थ राजसी अधर्मं धर्ममिति या मन्यते तमसा व्रता सर्वार्थान् विपरीतांश बुद्धिस्था पार्थ तामसी धृत्या या धारयते मनः प्राणेन्द्रियक्रियः योगिनां विचारिणा बुद्धिस्था पार्थ सात्विकी यया तु धर्मकामार्थान् धृत्या धारयते अर्जुन प्रसंगेन फलाकांक्षी बुद्धिस्था पार्थ राजसी यया स्वप्नं भयं शोकं विषादं मदमव्ययम् न विमुच्यते दुर्मेधा बुद्धिस्था पार्थ यया तामसी स्वप्नं भयं शोकं विषादं मदमेव च न विमुच्यते दुर्मेधा बुद्धिस्था पार्थ तामसी सुखं द्विदानीं त्रिविधं शृणु मे भरतर्षभ अभ्यासाद्रमते यत्र दुःखं तं च निगच्छति यत्तदग्रे भीषमिव परिणामे मृतोत्पमम् तत्सुखं सात्विकं प्रोक्तम् आत्मबुद्धिप्रसादजम् विषेन्द्रियसंयोगाद्यत्तदग्रे मृतोपमम् परिणामे विषमिव तत्सुखं राजसंस्मृतम् यदग्रे चानुबन्धे च सुखं मोहनमात्मनः निद्रानस्य प्रमादोस्तं न तत्तामसमुदाहृतम् तदस्ति पृथिव्यां वा दिवि देवेषु वा पुनः सत्त्वप्रकृतिजयमुक्तम् इदेपि शास्त्रेभिर्गुणम् ब्राह्मणक्षत्रियविशां शूद्राणां च परन्तप कर्माणि प्रविभक्तानि स्वभावप्रभवैर्गुणम् शमोदमस्तपः शौचं शान्तिरार्जवमेव च ज्ञानविज्ञानमस्तिक्यं ब्रह्म कर्म स्वभावः शौर्यं तेजो धृतिर्दाक्ष्यं युद्धे चाप्यपलायनम् दानमीश्वरभावस्य शास्त्रं कर्म स्वभावजम् ऋषिगौरक्षवाणिज्यं वैश्यकर्म स्वभावजम् परिचर्यात्मकः कर्म शूद्रस्यापि स्वभावजम् स्वे स्वे कर्मण्यविरत संसिद्धिं लभते नर स्वकर्मानिरतसिद्धि यथा विद्यते तच्छृणु यत प्रवृत्तिर्भूतानां येन सर्वमिदं तत स्वकर्मणातमविद्यं विद्धि सिद्धि विद्यते मानवः श्रेयान् स्वधर्मविगुण परधर्मासनुष्ठितः स्वभावनियतं कर्म कुर्वन्नाप्नोति किल्बिषम् सहजं कर्म कौन्तेय सदोषमपि न त्यजेत् सर्वारम्भा हि दोषेण धूमेनाग्निर्वावृताः असक्तबुद्धि सर्वत्र जितात्मा विगतस्पृह नैष्कर्म सिद्धि परमां सन्न्यासेनाधिगच्छति सिद्धिं प्राप्तो यथा ब्रह्म तथाप्नोति निबोध मे समासेनैव कौन्तेय निष्ठा ज्ञानस्य या परः बुद्ध्या विशुद्धया युक्तो धृत्यात्मानं नियम्य च शब्दादीन् विषयान् त्यक्ता रागद्वेषयोर्दश च विविक्तसेवि लघ्वासि अथवा कायमानस ध्यानयोगपरो नित्य वैराग्यं समुपाश्रितम् अहङ्कारं बलं दर्पं कामं क्रोधं परिग्रहम् विमुच्य निर्मो शान्तो ब्रह्म भूयाय कल्पते ब्रह्मभूतप्रसन्नात्मा न शोचति न काङ्क्षति समः सर्वेषु भूतेषु मद्भक्ति लभते पराम् भक्त्या मामभिजानाति
यावन्यचास्मि तत्त्वतः ततो मां ततो ज्ञात्वा विशते तदनन्तरं सर्वकर्माण्यपि सदा कुर्वाणो मद्वपाश्रय मत्प्रसादात् आप्नोति शाश्वतं पदमव्ययम् चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्परः बुद्धियोगमुपाश्रित्य मच्चित्तः भव मच्चित्त सर्वदुर्गाणि मत्प्रसादात् तरिष्यसि अथ चेत्त्वमहङ्कारं नोशस्यसि विनश्यति यदहङ्कारमाश्रित्य न योत्स्य इति मन्यसे मिथ्येषा व्यवसायस्ते प्रकृतिस्तां नियोष्यति स्वभावजेन कौन्तेय निबद्धस्वेन कर्मणा कर्तुनेष्यसि अन्मोहान् करिष्यस्य वशो ईश्वर सर्वभूतानां हृद्देश्वरदिन तिष्ठति रामाय सर्वभूतानि यदारूढानि मायया तमेव शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परां शान्तिः स्थानं प्राप्स्यसि शाश्वतम् इति ते ज्ञानमाख्यातं गुह्याद्गुह्यतरं मया विमृशेदशेषेण यथेषां शीतता कुरु सर्वगुह्यतमं भूय शृणु मे परमं वच विष्णुसि मे दृढमिति ततो वक्ष्यामि ते हितम् मन्मना भव मद्भक्तो मद्याजीवं नमस्कुरु मामेवश्य सत्यं ते प्रतिजाने प्रियोऽसि मे। सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं दासर्वपापेभ्यः मोक्षयिष्यामि मा शुच इदं ते न तपस्काय न भक्ताय कदाचन न चाशुषेवाचं न च मां योऽभ्यसूयते य इमं परमं गुह्यं मद्भक्ते स्वविधास्यति भक्तिमयि परं कृता मामेवश्यते संशयः न च तस्मान् मनुष्येषु कश्चिन्मे प्रियकृत्तमः भवेदानति मे तस्मात् धन्यप्रियतरो भुवि अध्यक्षते च य इमं धर्म्यं संवादमावयो ज्ञानयज्ञेन तेनाहमिष्टस्यामिति मे मतिः श्रद्धावान् अनसूयश्च शृणुयादपयो नरः सोऽपि मुक्तः शुभान् लोकान् प्राप्नुयात् पुण्यकर्मणः कश्चिदेतच्छ्रुतं पार्थ त्वैकाग्रेण चेतसा कश्चित् ज्ञानसम्मोहः प्रणष्टन्ते धनञ्जय अर्जुन उवाच नष्टो मोहस्मृतिर्लब्ध्वा त्वत्प्रसादान्मयाच्युत स्थितोऽस्मि गतसन्देहः करिष्ये वचनं तव सञ्जय उवाच इत्यहं वासुदेवस्य पार्थस्य च महात्मनः संवादमिमं श्लोष्य मद्भक्तरोमहर्षणम् व्यासप्रसादाः श्रुतवान् एतद्गुह्यमहं परम् योगं योगेक्षरात् कृष्णः साक्षात् कथयितः स्वयं राजन् संस्मृत्य संवादमिमद्भुतम् केशवार्जुनयो पुण्यरुष्यामि च मुहुर्मुहुः तच्च संस्मृत्य रूपमत्यद्भुतं हरे विस्मयो मे महाराजं रुष्यामि च पुनः पुनः यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धर तत्र श्रीविजयभूतिर्ध्रुवा नीतिर्मतिर्मम इति श्रीमद्भगवद्गीतासु सुपणीषु सुब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे मोक्षसन्न्यासयोगो नाम अष्टमोऽध्यायः अष्टादशोऽध्याय श्री गोपाल कृष्ण महाराज की जय। दंडवत प्रणाम। जय श्री चक्रधर। मोबाईल आणा पटकन। Mm-hmm.